साधु साधु महादेव कथयस्व महेश्वरा। येन सम्पद्विधानेन साधकानां जयप्रदं। विना जपं विना होमं विना मन्त्रं विनानुतिं। यस्य स्मरणमात्रेण साधको धरणीपतिः। शृणु देवी प्रवक्ष्यामि मातङ्गी कवचं परं। गोपनीयं प्रयत्नेन मौनेन जपमाचरेत्। मातङ्गी कवचं दिव्यं सर्वरक्षाकरं नृणां। कवित्वं च महत्त्वं च गजावाजिसुतादयः। शुभदं सुखदं नित्यम् अणिमादिप्रदायकं। ब्रह्मविष्णुमहेशानां तेषामाद्या महेश्वरी। श्लोकार्थं श्लोकमेकं वा यस्तु सम्यक् पठेन्नरः। तस्य हस्ते सदैवास्ते राज्यलक्ष्मीर्न संशयः। साधकः श्यामलां ध्यायन् कमलासनसंस्थितः। योनिमुद्रां करे बद्ध्वा शक्तिध्यानपरायणः। कवचं तु पठेद्यस्तु तस्य स्युः सर्वसम्पदः। पुत्रपौत्रादिसम्पत्तिरन्ते मुक्तिश्च शाश्वती। ब्रह्मरन्ध्रं सदा पायात् श्यामला मन्त्रनायिका। ललाटं रक्षतां नित्यं कदम्बेसी सदा मम। भ्रुवौ पायच्छ सुमुखी अव्यान्नेत्रे च वैणिकी। वीणावती नासिकां च मुखं रक्षतु मन्त्रिणी। सङ्गीतयोगिनी दन्तान् अव्यादोष्ठौ सुखप्रिया। चुबुकं पातु मे श्यामा जिह्वां पायान् महेश्वरी। कर्णौ देवी स्तनौ काली पातु कात्यायिनी मुखम्। नीपप्रिया सदा रक्षेत् उदरं मम सर्वदा। प्रियङ्करी प्रियव्यापी नाभिं रक्षतु मुद्रिणी। स्कन्धौ रक्षतु सर्वाणि भुजौ मे पातु मोहिनी। कटिं पातु प्रधानेशी पातु पादौ च पुष्पिणी। आपादमस्तकं श्यामा पूर्वे रक्षतु पुष्टिदा। उत्तरे त्रिपुरा रक्षेद्विद्या रक्षतु पश्चिमे। विजया दक्षिणे पातु मेधा रक्षतु चानले। प्राज्ञा रक्षतु नैऋत्यां वायव्यां शुभलक्षणा। ईशान्यां रक्षताद्देवी मातङ्गी शुभकारिणी। ऊर्ध्वं पातु सदा देवी देवानां हितकारिणी। पाताले पातु मां नित्या वासुकी विश्वरूपिणी। अकारादिक्षकारान्ता मातृकारूपधारिणी। आपादमस्तकं पायात् अष्टमातृस्वरूपिणी। अवर्गसम्भवा ब्राह्मी मुखं रक्षतु सर्वदा। कवर्गस्था तु माहेशी पातु दक्षभुजं तथा। चवर्गस्था तु कौमारी पायान्मे वामकं भुजं। दक्षपादं समाश्रित्य टवर्गं पातु वैष्णवी। तवर्गजन्मा वाराही पायान्मे वामपादकं। तथापवर्गजेन्द्राणी पार्श्वादीन् पातु सर्वदा। यवर्गस्था तु चामुण्डा हृद्दोर्मूले च मे तथा। हृदादिपाणिपादान्ता जठराननसंज्ञिकम्। चण्डिका च सवर्गस्था रक्षतां मम सर्वदा। विशुद्धं कण्ठमूलं तु रक्षतात् षोडशस्वराः। ककारादिठकारान्ता द्वादशार्णं हृदम्बुजम्। मणिपूरं डाधिभान्ता दशवर्णस्वरूपिणी। स्वाधिष्ठानं तु षट्पत्रं वादिलान्तस्वरूपिणी। वादिसान्तस्वरूपाव्यान् मूलाधारं चतुर्दलं हंक्षार्णमग्न्याद्विदलं भ्रुवोर्मध्यं सदावतु। अकारादिक्षकारान्ता मातृका बीजरूपिणी। मातङ्गी मां सदा रक्षेदापादतलमस्तकम्। इमं मन्त्रं समुद्धार्य धारयेद्वामके भुजे। कण्ठे वा धारयेद्यस्तु स वै देवो महेश्वरः। तं दृष्ट्वा देवताः स्वराः प्रणमन्ति सुदूरतः। तस्य तेजः प्रभावेन सम्यग् गन्तुं न शक्यते। इन्द्रादीनां लभेत् सत्यं भूपतिर्वसगो भवेत्। वाक्सिद्धिर्जायते तस्या अणिमाद्यष्टसिद्धयः। अज्ञात्वा कवचं देव्याः श्यामलां यो जपेन्नरः। तस्यावश्यं तु सा देवी योगिनी भक्षयेत्तनुम्। इह लोके सदा दुःखम् अतो दुःखी भविष्यति। जन्मकोटि सदा मूको मन्त्रसिद्धिर्न विद्यते। गुरुपादौ नमस्कृत्य यथा मन्त्रं भवेत् सुधीः। तथा तु कवचं देव्याः सफलं गुरुसेवया। इह लोके नृपो भूत्वा पठेन्मुक्तो भविष्यति। बोधयेत् परशिष्याय दुर्जनाय सुरेश्वरी। निन्दकाय कुशीलाय शक्तिहिंसापराय च। यो ददाति न सिद्ध्येत मातङ्गी कवचं शुभम्। न देयं सर्वदा भद्रे प्राणैः कण्ठगतैरपि। गोप्याद्गोप्यतरं गोप्यं गुह्याद्गुह्यतमं महत्। दद्याद्गुरुः सुशिष्याय गुरुभक्तिपराय च। शिवे नष्टे गुरुस्त्राता गुरौ नष्टे न कश्चन। श्री राजश्यामला कवचम्।